गोविन्द। ओम श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ एकोनचत्वारिंशोऽध्यायः। श्रीशुक उवाच सुकोपविष्टः पर्यङ्के रामकृष्णोर्मानितः लेभे मनोरथान् सर्वान् पतियान् स चकारः। किमलभ्यं भगवती प्रसन्ने श्रीनिकेतने तथापि तत्परा राजन् न हि वाञ्छन्ति किञ्चन। सायन्तनाशनं कृत्वा भगवान् देवकीसुतः सुहृत्सुवृत्तं कंसस्य पप्रच्छान्यच्चिकीर्षितं। श्रीभगवान् उवाच तात संज्ञागतः कच्चित् स्वागतं भद्रमस्तु वः अपि स्वज्ञातिबन्धूनाम् अनमीवमनामयम्। किं नु न कुशलं पृच्छे येदमाने कुलामये कंसे मातुलनाम्यङ्ग स्वानाम्नस्तत्प्रजासु च अहो अस्मदभूद्भूरि पित्रोर्वृजिनमार्ययोः यद्धेतोः पुत्रमरणं यद्धेतोर्बन्धनं तयोः। भेष्ट्याद्यदर्शनं स्वानां मह्यं वसौम्यकाङ्क्षितं सञ्जातं वर्ण्यतां तात तवागमनकारणं। श्रीशुक उवाच पृष्टो भगवता सर्वं वर्णयामास माधवः वैरानुबन्धं यदुषु वसुदेववधोद्यमं यत्सन्देशो यदर्थं वा दूतः सम्प्रेषितः स्वयं यदुक्तं नारदेनास्य स्वजन्मानकदुन्दुभेः। श्रुत्वा क्रूरवचः कृष्णो बलश्च परवीरः प्रहस्य नन्दं पितरं राज्ञादिष्टं विजज्ञतुः। गोपान् समादिशत्सोऽपि गृह्यतां सर्वगोरसः उपायनानि गृह्णीध्वं युज्यन्तां शकटानि च यास्यामश्वो मधुपुरीं दास्यामो नृपतेरसान् द्रक्ष्यामः सुमहत्पर्व यान्ति जानपदा किल। एवमाघोषयत् क्षत्रा नन्दगोपस्वगोकुले गोप्यस्तास्तद्वुपश्रुत्य बभूवुर्व्यथिता वृषं रामकृष्णौ पुरीं नेतुम् अक्रूरं व्रजमागतं। काश्चित्तत्कृतः हृत्ताप श्वासम्लानमुखश्रियः श्रंसद्दुकूलवलय केशग्रन्थ्यश्च काश्चन अन्याश्च तदनुध्यान निवृत्ता शेषवृत्तयः नाभ्यजानन्निमं लोकम् आत्मलोकं गता इव स्मरन्त्यश्चापराशौरेः अनुरागस्मितेरिताः हृदि स्पृशश्चित्रपथा गिरः सम्मुमुहुः स्त्रियः गतिं सुललितां चेष्टां स्निग्धहासावलोकनं शोकापहानि नर्माणि प्रोद्धामचरितानि च चिन्तयन्त्यो मुकुन्दस्य भीता विरहकातराः समेता सङ्गशः प्रोचुः अश्रुमुख्यो अच्युताशयाः। गोप्य ऊचुः अवो विधातस्तव न क्वचिद्धयां संयोज्य मैत्र्या प्रणयेन देहिनः तांश्चाकृतार्तान् वियुनक्ष्य पार्थकं विक्रीडितं तेर्बकचेष्टितं यथा यस्त्वं प्रदर्श्यासितकुन्तलावृतं मुकुन्दवक्त्रं सुकपोलमुन्नसं शोकापनोदस्मितलेशसुन्दरं करोषि पारोक्ष्यमसाधु ते कृतं। क्रूरस्त्वम् अक्रूरसमाज्ञया चक्षुर्हि दत्तं हरसे भताज्ञवत् येनैकदेशे अखिल सर्गसौष्ठवम्
त्वदीयमद्राक्ष्म वयं मधुद्विषः न नन्दसूनुः क्षणभङ्गसौहृदः समीक्षते न स्वकृतातुरा बत विहाय गेहान् स्वजनान् सुतान् पतीन् तद्धास्यमद्धोपगता नवप्रियः सुखं प्रभाता रजनीयमाशिषः सत्या बभूव पुरयोषितां ध्रुवम् आसम्प्रविष्टस्य मुखं व्रजस्पतेः पास्यन्त्यपाङ्गोत्कलितस्मितासवम् तासां मुकुन्दो मधुमञ्जुभाषितैः गृहीतचित्तः परवान्मनस्व्यपि कथं पुनर्नः प्रतियास्यते भला ग्राम्या सलज्जस्मितविभ्रमैर्भ्रमन् अद्य ध्रुवं तत्र दृशो भविष्यते दाशार्गभोजान्दकवृष्णिसात्वतां महोत्सवश्रीरमणं गुणास्पदं द्रक्ष्यन्ति ये चाध्वनिदेवकी सुतम् एतद्विदस्या करुणस्य नाम भूते अक्रूर इत्येतदतीव दारुणः योऽसावनाश्वास्य सुदुःखितं जनं प्रियात् प्रियं नेष्यति पारमध्वनः अनार्द्रतीरेषु समास्थितो रतं तमन्वमीच त्वरयन्ति दुर्मदाः गोपानोभिस्तविरैरुपेक्षितं दैवं च नोद्य प्रतिकूलं ईहते निवारयामः समुपेत्य माधवं किं नो करिष्यन् कुलवृद्धबान्धवाः मुकुन्दसङ्गान् निमिषार्धदुस्त्यजाद् दैवेन विद्वंसितदीनचेतसां यस्यानुरागललितस्मितवल्गुमन्त्र लीलावलोकपरिरम्भणरासगोष्ठ्यां नीतास्मनः क्षणमिव क्षणदाविनातं गोप्यः कथं वतितरेम तमो दुरन्तम् यो नः क्षये व्रजमनन्तसखः परीतो गोपैर्विशन् कुररजश्चुरितालकसृक् वेणुं क्वणन् स्मितकटाक्षनिरीक्षणेन चित्तं क्षिणोत्यमुमृतेनु कथं भवेम। श्रीशुक उवाच एवं ब्रुवाणा विरहातुराभृशं व्रजस्त्रियः कृष्णविषक्तमानसाः विसृज्य लज्जां रुरुधु स्म सुस्वरं गोविन्द दामोदर माधवेति स्त्रीणां एवं रुदन्तीनाम् उदिते सवितर्यथ अक्रूरश्चोदयामास कृतमैत्राधिको रथम् गोपास्तमन्वसज्जन्त नन्दाध्याशकटैस्ततः आधायोपायनं भूरि कुम्भान् गोरससंवृतान् गोप्यश्च दयितं कृष्णम् अनुव्रज्यानुरञ्जिताः प्रत्यादेशं भगवतः काङ्क्षन्त्यश्चावतस्तिरे तास्तथा तप्यतिर्वीक्ष्य स्वप्रस्थानीयधूतमः सान्त्वयामास सप्रेमैः आयास्य इति दौत्यकैः यावदालक्ष्यते केतुः यावद्रेणुरथस्य च अनुप्रस्थापितात्मानो लेख्यानीवोपलक्षिताः तानि राशानि ववृतुः गोविन्द विनिवर्तने विशोकाहनिन्युः गायन्त्यः प्रियचेष्टितं भगवानपि सम्प्राप्तो रामाक्रूरयुतो नृप रतेन वायुवेगेन काळिन्दीमघनाशिनीं तत्रोपस्पृश्य पानीयं पीत्वा मृष्टं मणिप्रभं वृक्षषण्डम् उपव्रज्य स रामो रथमाविशत् अक्रूरस्ता उपामन्त्र्य निवेश्य च रथोपरि काळिन्द्या हृदमागत्य
स्नानं विधिवदाचरत् निमज्य तस्मिन् सलिले जपन् ब्रह्म सनातनं तावेव ददृशे अक्रूरो रामकृष्णौ समन्वितौ तौ रतस्तौ कथम् इह सुतावानकदुन्दुभेः तर्हि स्वित्स्यन्धनेन स्त इत्युन्मज्य व्यचष्टसः तत्रापि च यथा पूर्वम् आसीनौ पुनर्येव सः न्यमज्जद्दर्शनं यन्मे मृषा किं सलिले तयोः भूयस्तत्रापि सोद्राक्षीत् स्तूयमानमहेश्वरम् सिद्धचारणगन्धर्वैः आसुरैर्नतगन्धरैः सहस्रशिरसं देवं सहस्रपनमौलिनं नीलाम्बरं बिसश्वेतं शृङ्गैश्वेतम् इव स्थितं तस्योत्सङ्गे घनश्यामं पीतकौशेयवाससं पुरुषं चतुर्भुजं शान्तं पद्मपत्रारुणीक्षणं चारुप्रसन्नवदनं चारुहासनिरीक्षणं शुभ्रोन्नसं चारुकर्णं सुखपोलारुणाधरं प्रलम्बपीवरभुजं तुङ्गां सोरस्थलश्रियं कम्बुकण्ठं निम्ननाभिं वलिमत्पल्लवोधरं बृहत्कटितटश्रोणी करभोरुद्वयान्वितं चारुजानुयुगं चारु जङ्गायुगलसंयुतं तुङ्गगुल्फारुणनकव्रातधीदिभिर्वृतं नवाङ्गुल्यङ्गुष्ठधलैः विलसत्पादपङ्कजं सुमहार्हमणिव्रात किरीटकटकाङ्गदैः कटिसूत्रब्रह्मसूत्र हारनूपुरकुण्डलैः व्राजमानं पद्मकरं शङ्खचक्रगदाधरं श्रीवत्सवक्षसम्भ्राजते कौस्तुभं वनमालिनं सुनन्दनन्दप्रमुखैः पार्षदैः सनकादिभिः सुरेशैर्ब्रह्ममरुद्राद्यैः नवभिश्च द्विजोत्तमैः प्रह्लादनारदवसुप्रमुखैः भागवतोत्तमैः स्तूयमानं पृथग्भावैः वचोभिरमलात्मभिः श्रिया पुष्या गिरा कान्त्यां कीर्त्या तुष्येलयोर्जया विद्यया शक्त्या मायया च निषेवितं विलोक्य सुभृशं प्रीतो भक्त्या परमया युतः हृष्यत्तनूरुहो भाव परिक्लिन्नात्मलोचनः गिरा गद्गदया स्तौषीत् सत्त्वमालम्ब्य सात्वतः प्रणम्य मूर्ध्नावहितः कृताञ्जलिपुटः शनैः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरप्रतियाने 39:अध्यायः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ 40:अध्यायः। अक्रूर उवाच नतोऽस्म्यहं त्वा किल हेतुं नारायणं पूरुषमाध्यमव्ययं यन्नाभिजातादरविन्दकोशाद् ब्रह्मा विरासीद् यत एष लोकः भूस्तोऽयमग्निः पवनः कमादिः मगानजातिर्मन इन्द्रियाणि सर्वेन्द्रियार्था विबुधाश्च सर्वे
ये हेतवस्ते जगतोऽङ्गभूताः नैते स्वरूपं विदुरात्मनस्ते यजादयो नात्मतया गृहीताः अजोऽनुबद्धः गुणैरजाया गुणात् परं वेदन ते स्वरूपम् त्वां योगिनो यजन्त्यद्धा मगापुरुषम् ईश्वरं साध्यात्मं साधिभूतं च साधिदैवं च साधवः त्रय्या च विद्यया केचित् त्वां वैवैतानिका द्विजाः यजन्ते विततैर्यज्ञैः नानारूपामराज्ञया ये के त्वाखिल कर्माणि सन्न्यस्योपशमं गताः ज्ञानिनो ज्ञानयज्ञेन यजन्ति ज्ञानविग्रहम् अन्ये च संस्कृतात्मानो विधिना विहितेन ते यजन्ति त्वन्मया स्वां वै बहुमूर्त्येकमूर्तिकम् त्वां येवान्ये शिवोक्तेन मार्गेण शिवरूपिणं बहुवाचार्यविभेदेन भगवन् समुपासते सर्व एव यजन्ति त्वां सर्वदेवमहेश्वरं येऽप्यन्यदेवता भक्ता यद्यप्यन्यधियः प्रभो यताद्रिप्रभवानद्यः पर्जन्या पूरिता प्रभो विशन्ति सर्वतः सिन्धुं तद्वत्त्वां गतयोऽन्ततः सत्वं रजस्तम इति भवतः प्रकृतिर्गुणाः तेषु हि प्राकृतः प्रोता आब्रह्मस्तावराधयः तुभ्यं नमस्ते स्वविशक्तदृष्टये सर्वात्मने सर्वधियां च साक्षिणे गुणप्रवाहोऽयमविद्यया कृतः प्रवर्तते देवनृतिर्यगात्मसु अग्निर्मुखं देवनिरङ्घ्रिरीक्षणं सूर्यो नभो नाभिरतो दिशश्रुतिः द्यौः कं सुरेन्द्रास्तव बाहवोर्नवाः कुक्षिर्मरुत्प्राणबलं प्रकल्पितं रोमाणि वृक्षौषधयः शिरोरुगा मेघाः परस्यास्ति नखानि तेद्रयः निमेषनं रात्र्यगणि प्रजापतिः मेढ्रस्तु वृष्टिस्तव वीर्यमिष्यते त्वय्यव्ययात्मन् पुरुषे प्रकल्पिता लोकाः सपाला बहुजीवसङ्कुलाः यथा जले सञ्जिगते जलौकसः अप्युधुम्भरे वा मशका मनोमये यानि यानि रूपाणि क्रीडनार्थं बिभर्षिः तैरामृष्टशुचो लोका मुदा गायन्ति ते यशः नमः कारणमत्स्याय प्रलयाब्धिचराय च हयशीर्ष्णे नमस्तुभ्यं मधुकैढभमृत्यवे अकूपाराय बृहते नमो मन्दरधारिणे क्षिद्युद्धारविहाराय नमः सोकरमूर्तये नमस्ते अद्भुतसिंहाय साधुलोकभयापः वामनाय नमस्तुभ्यं क्रान्तत्रिभुवनाय च नमो भृगूनां पतये तृप्तक्षत्रवनच्चिधे नमस्ते रघुवर्याय रावणान्तकराय च नमस्ते वासुदेवाय नमः सङ्कर्षणाय च प्रद्युम्नायानिरुद्धाय सात्वतां पतये नमः नमो बुद्धाय शुद्धाय दैत्यदानवमोहिने म्लेच्छप्रायक्षत्रहन्त्रे नमस्ते कल्किरूपिणे भगवन् जीवलोकोऽयं मोहितस्तव मायया अहं ममेत्य सद्ग्राहो भ्राम्यते कर्मवर्त्मसु
अहं चात्मात्मजागार दारार्थस्वजनादिषु भ्रमामि स्वप्नकल्पेषु मूढसत्यधिया विभो अनित्यानात्मदुःखेषु विपर्ययमतिर्ह्यहं द्वन्द्वारामस्तमोविष्टो न जानीत्वात्मनः प्रियम् यथा बुधो जलं हित्वा प्रदिच्छन्नं तदुद्भवैः अभ्येति मृगतृष्णां वै तद्वद्वाहं पराङ्मुखः नोत्सहेऽहं कृपणधीः कामकर्महतं मनः रोद्धुं प्रमादिभिश्चाक्षैः ह्रियमाणं इतस्ततः सोऽहं तवाङ्घ्रियुपगतोऽस्म्यसतां दुरापं दच्चाप्यहं भवदनुग्रह ईश मन्ये पुंसो भवेद्यर्हि संसरणाभवर्गः त्वय्यब्जनाभसदुपासनया मती स्यात् नमो विज्ञानमात्राय सर्वप्रत्ययहेतवे पुरुषेशप्रधानाय ब्रह्मणे अनन्तशक्तये नमस्ते वासुदेवाय सर्वभूतक्षयाय च ऋषिकेश नमस्तुभ्यं प्रपन्नं पाहि मां प्रभो। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संगीतायां दशमस्कन्धे पूर्वार्धे अक्रूरस्तुतिर्नाम 40 अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।